गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम्। हवन् देवी जुजुषाणा घृताची शग्मान्नो वाचमुशती शृणोतु। वाग्देव्यै नमः। ॐ अस्य श्रीललितासहस्रनामस्तोत्रमाला मन्त्रस्य वशिन्यादिवा।